भृङ्गीच्छानटनोत्कटः करिमदग्राही स्फुरन् माधवाल्लादो नादयुतो महासितवपुः पञ्चेषु न चादृतः सत्पक्षः सुमनो वनेषु सपुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरताम् श्रीशैलवासी विभुः कारुण्यामृतवर्षिणं घनविपद्ग्रीष्मच्छिदा कर्मठम् विद्या सस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिं नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धरसदा त्वां मे मनश्चातकः आकाशेन शिखीसमस्तफणिनां नेत्राकलापीनतानुग्राहि प्रणवोपदेशनिनदैः केकीति योगीयते श्यामां शैलसमुद्भवां घनरुचिम् दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे सन्ध्याघर्मदिनात्ययो हरिकराघातप्रभूतानकध्वानो वारिदगर्जितम् दिविषदां दृष्टिच्छटा चञ्चला भक्ताषाप वितति वृष्टिर्मयूरी शिवा यस्ज्ज्वलतांडव विजयते तम नीलकंठम भजे वेद्याय तेजसेपै वेद्यायसाध्यायते त्रिजगतः संरक्षणोद्योगिने ध्येयायाखिलयोगिभिः सुरगणैः गेयाय मायाविने सम्यक्ताण्डवसम्भ्रमाय जटिने सेयं नतिशम्भवे